काषायमं सुखमिव प्रकटं ततानः माणिक्यकुण्डलरुसिं ममता विरोधी श्रुत्यन्तसीमनिरदः सुतरां चकास्ति कामाक्षि दावग कडाक्षयदधीश्वरोऽसौ पाषाण एव हरिनीलमणिः दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलतमे सगिमा तदस्ते कामाक्षि शून्यमुपमानमभाङ्गलक्ष्म्याः शृङ्गारविप्रमदिसुतरां सलज्जा नासाक्रमौक्तिकरुसा कृतमन्तहासा श्यामा कडाक्ष सुषमादवयुक्तमेतत् कामाक्षि सुम्पतितिहं परवक्त्रबिम्बम् नीलोद्बलेन मधुबेन च दृष्टिपादः कामाक्षि तुल्य इति ते कदमामनन्ति शैत्येन निन्दति यदन्वहमिन्दुबातान् पातोरुहेण यदसौ कलहायदे च ओष्ठप्रभापडलविवितुभमुत्रिदेते परुवल्लिवीसि सुभगे मुखकान्तिसिन्तौ कामाक्षी वारिपरपूरण लम्पमानः कालाम्बुवाकसरणिं लभते कडाक्षः मन्दस्मितैः धवलिता मणिकुण्डलांसु सम्पर्कलोहितरुषिस्त्वदभाङ्कतारा कामाक्षी मल्लिकुसुमैः नवपल्लवै च नीलोद्बलै च रसिदेव विपातिमाला कामाक्षी शीतलकृपारसनिर्जराम्बः सम्पर्कभक्ष्मलरुषिस्तदभाङ्कमाला कोभिः सदा पुररिभोः अभिलष्यमाना दूर्वाकतम्पकविडम्बनमातनोति हृत्पङ्कजं मम विकासयदु प्रमुष्णन् उल्लासमुद्बलरुसेः तमसां निरोता दोषानुबङ्कजडदां जगदां दुनानः कामाक्षि वीक्षणविलास दिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि दावककटाक्षदमः प्ररोहः प्रत्यङ्मुखं तु नयनं स्तिमितं मुनीनां प्रागास्यमेव नयदीदि परं विचित्रं कामाक्षि वीक्षणरुषा युधि निर्जितं दे नीलोद्बलं निरवशेषकथाभिमानम् आगत्य तत्परिसरं श्रवणावदं स व्याजेन नूनमभयार्तनमातनोति आश्चर्यमम्ब मदनाभ्युदयावलम्बः कामाक्षि सञ्चलनिरीक्षणविभ्रमस्ते धैर्यं वितूयदनुते कृतिरागबन्तं सम्पोस्तदेव विपरीतदया मुनिना जन्तोः सकृत्प्रणमतो जगदीट्यतां च तेजस्विदां च निशिदां च मदिं सपायां कामाक्षी माक्षि गजरीमिव वैखरीं च लक्ष्मीं च भक्ष्मलयदीक्षणवीक्षणं ते कादम्पिनी किमयतेन जलानुसङ्कम्। बृङ्कावळे किमुररी गुरुतेन पद्मं किं वा कलिन्तदनया सह तेन भङ्गं कामाक्षि निश्चयपदं न दवाक्षि लक्ष्मीः काकोलभावकतृणीकरणोऽपि दक्षः कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलदमोऽभ्यनुभारतं दे चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूरपरिवृत्वर्तितमम्बमोह कन्दोत्कदं भवमयं विषपातपं मे तुङ्गं सिनत्तु दुहिनात्रिसुदे भवत्याः काञ्चीपुरेश्वरि कटाक्ष कुडारतारा कामाक्षी घोरभवरोगचिकित्सनार्थम् अप्यर्थदेशिककटाक्षभिषक् प्रसादात् तत्रापि देवि लभते सुकृती कदाचित् अत्यन्तदुर्लभमपाङ्कमहौषधं दे कामाक्षी देशिककृपाङ्गुरमाश्रयन्तो नानादभो नियमनासिदभासबन्ताः वासालयं तव कटाक्षमं महान्तः लब्ध्वा सुखं समतियो विसरन्ति लोके साकूतसलम्पितगर्पितमुक्तहासं व्रीडानुरागसगचारि विलोकनं देये कामाक्षी कामपरिबन्तिनि मारवीर साम्राज्यविप्रमदचां सफलीकरोति कामाक्षी विप्रमबलैकनिधिर्विताय भ्रूवल्लिसापकुडिलीकृतिमेव चित्रं स्वाधीनतां धवनिनाय च साङ्कमौले रङ्कार्तराजसुकलाभमबाङ्कवीरः कामाङ्कुरैः निलयस्तव दृष्टिपादः कामाक्षी भक्तमनसां प्रददाति कामान् राकान्विदः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां कालाम्बुवाहनिवहैः कलहायते दे कामाक्षि कालि मम देन सदा कटाक्षः चित्रं तदापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षी मन्मदरिपुं प्रतिमारताप मोहान्धकारजलदाहमनेन नृत्यन् दुष्कर्मकञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे सकरुषिः द्वदभाङ्कगेही कामाक्षी मन्मदरिभोः अवलोकनेषु गान्तं वयोजमिव दावहमक्षिपादं प्रेमाकमो दिवसवद्विकसीकरोति लज्जाबरो रजनिवन्मुकुलीकरोति मूको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पदे त्रिदशराजदि किं पसानः कामाक्षी केवलमुपक्रमकाल एव लीलातरङ्कितकटाक्षरुषः क्षणं ते नीलालगा मधुकरन्ति मणज्ञनासा मुक्तारुसः प्रकटरूढपि साङ्कुरन्ति कारुण्यमम्बमकरन्तति कामकोटि मन्ये ददः कमलमेव विलोचनं दे आकाङ्क्ष्यमानफलदानविचक्षणायाः। कामाक्षि दावक कटाक्षः कामधेनोः सम्पर्क एव कथमम्प विमुक्तपाश बन्ताः स्फुटन्तनुपृतः पसुधां त्यजन्ति। संसारधर्म परिदाभजुषां नराणां कामाक्षि शीतलतराणि तवेशितानि सन्द्रादबन्दिगणचन्दनकर्तमन्ति मुक्ता गुणन्ति हिमवारिणि शेषनन्ति प्रेमाम्बुरासि सददस्नपितानि चित्रं कामाक्षि दावक कटाक्षनिरीक्षणानि सन्दुक्षयन्ति मुहुरिन्दनाराशिरीत्या मारतृहो मनसि मन्मदचित्रभानुं कालाञ्चन प्रतिपदं कमनीयकान्त्या कन्दर्पतन्द्रकलया कलितानुभावं काञ्चीविहाररसिके खलु सार्तिचोरं कल्लोलयस्वमयिते करुणाकटाक्षं क्रान्तेन मन्मदमदेन विमोह्यमान स्वान्तेन सूदतरुमूलकदश्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रान्तेन मां जननि काञ्चीपुरी विभूषे। कामाक्षि केऽपि सुजनास्त्वदबाङ्कसङ्के कण्ठेन कन्तलितकालिमसम्प्रदायाः उत्तं सकल्पितसकोरकुडुम्बभोषा नक्तं दिवप्रसवभूनयना भवन्ति नीलोद्बलप्रसवकान्तिनिदर्शनेन कारुण्यविप्रमजुषादव वीक्षणेन कामाक्षि कर्मजलतेः कलसीसुतेन पासत्रयाद्वयममे परिमोचनीयाः। अत्यन्तसञ्चलम् अकृत्रिममञ्जनं किं जङ्कारभङ्गिरहिता किमु बृङ्कमाला धूमाङ्गुरः किमु हुदाचन सङ्कहीनः कामाक्षि नेत्ररुसि नीलिमकन्तलिते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्ति बीजाय विप्रममदोदयकूर्णिताय कन्दर्पदर्पपुनरुद्भवसिद्धिदाय कल्याणदाय दवदेवि तृकञ्चलाय दर्पाङ्कुरो मकरकेदनविप्रमाणां निन्दाङ्गुरो वितलितोद्बलचादुरीणां दीपाङ्कुरो भवदमिश्रकदम्पकानां कामाक्षि पालयतु मां वदबाङ्कपादः। कैवल्यदिव्यमणिरोहणपर्वतेभ्यः कारुण्यनिर्जरभयः कृतमज्जनेभ्यः कामाक्षि किङ्करिदसङ्गरमानसेभ्यः देभ्यो नमोऽस्तु तव वीक्षणविप्रमेभ्यः। अल्पीय एव नवमुद्बलमम्बहीना मीनस्य वासरनिरम्बुरुहां च किं वा दूरे मृकीतृकसमञ्जसमञ्जनं च कामाक्षि वीक्षणरुसौदव दर्कयामः। मिश्रीभवत्करलबङ्किलचाङ्करोरः सीमाङ्कणे किमभिरिङ्कनमाददानः हेलावधूतललितस्रवणोद्बलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः। प्रौढीकरोति विदुषां नवसूक्तिदाडी सूताडवीषु बुधगोकिलाल्यमानं मात्वीरसं परिमलं च निरर्कलं ते कामाक्षि वीक्षणविलासवसन्तलक्ष्मीः कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुहृदिनः सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बुतरङ्कबङ्कीं कामाक्षि किं तव कटाक्षमहाम्बुवाहः। जागर्ति देवि करुणासुखसुन्दरी दे ताडङ्गरत्नरुसिदाडिमकण्ठचोने कामाक्षि निर्परकटाक्षमरीपुंश माहेन्द्रनीलमणिपञ्जरमध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावात् आक्रामदि श्रुतिमसौ तव दृष्टिपादः किं च स्फुटं कुटिलतां प्रकटीकरोति भ्रूवल्लरी परिचितस्य फलं किमेतत्। एषा दवाक्षिसुषमा विषमायुधस्य नारासवर्सलहरे नगराजकन्ये सङ्के करोति च तदा हृदि धैर्यमूत्रां श्रीकामकोटियदशौचिशिरांशुमौलेः। पानेन पुष्पधनुसग परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोनेन कोमलतृसहद्दव कामकोटी सोनेन सोऽसयसि वे मम शोकसिन्धुं मारद्रुहा मुकुटसीमनिलाल्यमाने मन्दाकिने वयसि ते कुडिलं सरिष्णुः कामाक्षि कोबरभसात्वलमानमीन सन्देहमङ्कुरयदि क्षणमक्षिपादः। कामाक्षि संवलितमौक्तिककुण्डलांसु सञ्जसितश्रवणसामरचातुरीकः स्तम्भे निरन्तरमबाङ्कमये भवत्या पत्तत्सकास्ति महरध्वजमत्तहस्ति यावत्कटाक्षरजनी समयागमस्ते कामाक्षि धावत शिरान्नमदां नराणाम् आविर्भवत्यमृततीतिबिम्बम्ब संविन्मयं हृदयपूर्वगिरीन्द्रशृङ्गे कामाक्षि कल्पविडबीव भवत्कटाक्षो तित्सुः समस्तविभवं नमतां नराणां भृङ्गस्य नीलनलिनस्य च गान्धिसम्पत् सर्वस्वमेव हरतीति परं विचित्रम् अत्यन्तशीतलमनर्गलकर्मभाग काकोलहारिसुलभं सुमनो पिरेदत् पीयूषमेव दववीषणमम्ब किं तु कामाक्षि नीलमिदमित्ययमेव भेदः। अज्ञातभक्तिरसमप्रसरद्विवेकम् अत्यन्तगर्वमनतीत समस्तशास्त्रम् अप्राप्तसत्यमसमीपगतं च मुक्तेः कामाक्षि नैव तव काङ्क्षितदृष्टिपादः। पादेन लोचनऋषेः तव कामकोटि भूतेन पादकभयोधिभयादुराणां भूतेन देन नवकाञ्चनकुण्डलांसु वीतेन चीदलयभूधरकन्यके मां एतत्कटाक्षसदकं घनसाररम्यं भक्त्या सकृत्पठति यः। कृतनित्यकर्मा तस्मै प्रसीदति तरां किल कामकोटिः धर्मार्थकाममधुलं परमञ्च सौख्यम्। इति श्रीकटाक्षशतकं सम्पूर्णं। श्रीमहापेरियवा पोற்றி போற்றி.